योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य एतस्य श्रावणमासस्य च अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः सद्ग्रन्थसमुपासकाः भवन्तः सर्वेपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोरवात्सल्येन अद्य पुनरेकवारं परमपावनेऽस्मिन् श्रावणमासे शुक्लपक्षे सप्तम्यां गुरुवासरे एतदनुसारं जुलै मासस्य 31तमे दिनाङ्के 25-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सुविराजमानं परमात्मानं नत्वा भवतां समेषां स्वागतं च कृत्वा पुनरेकवारं वयं मिलित्वा मङ्गलाचरणपूर्वकं स्वजीवनं मङ्गलं कर्तुं मङ्गलग्रन्थस्य यात्रां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः अस्माकं जीवनोत्कर्षविषये चिन्तनशीलाः सन्ति। आत्मलाभाय का यात्रा कर्तव्या तद् निरूपयन्ति। यात्रायाम् अस्याम् अस्माकं स्थितिः आसीत् चिदात्मनि सदानन्दे देहारूढामहं धियं निवेश्य लिङ्गमुत्सृज्य केवलो भव सर्वदा। श्लोकस्य तात्पर्यम् एतावदेव अस्ति यत् त्वं केवलो भव अर्थात् असंगो भव। तर्हि असंगः इति एका स्थितिः अर्थात् वयं सर्वेपि संगे भवामः। संगे भवामः इति कृत्वा शरीराणि धृत्वा समये समये आगच्छामः। अतः भगवत्पादाः कथयन्ति लिङ्गशरीरम् उत्सृज्य त्वम् असंगो भव येन पुनः स्थूलशरीरस्य प्राप्तिर्न भविष्यति। मनुष्यस्य स्वभावः प्रथमावस्थायां प्रारम्भदशायां मनुष्यः देहारूढः भवति। पश्चात् अग्रे गत्वा शनैः शनैः कदाचित् स्थूलशरीरे प्रीतिर्न भवति चेत् सूक्ष्मशरीरे वा सूक्ष्मशरीरं प्रविशति वा तां दशां प्राप्नोति। किन्तु मनुष्यस्य प्रायः जनानां तृतीयशरीरविषये तु चिन्तनमपि नास्ति, चिन्तापि नास्ति,
एवं च ज्ञानमपि नास्ति, अर्थात कारण शरीरम। भगवत्पादाः कथयन्ति लिंग शरीरम उत्सृज्य असंगो भव। ततः परम अग्रे भगवत्पादाः कथयन्ति यत्रेष जगदाभासो दर्पणान्तः पुरं यथा तद्ब्रह्माहमिति ज्ञात्वा कृतकृत्यो भविष्यसि। आदौ पदच्छेदः। यत्र एषः जगदाभासः दर्पणान्तः पुरं यथा तत् ब्रह्म अहम इति ज्ञात्वा कृतकृत्यः भविष्यसि इति पदच्छेदः। भगवत्पादाः कथयन्ति यदि अहं यत् कथयामि वा मम या अनुभूतिः वर्तते, यं मार्गमहं दर्शयामि, निर्देशं करोमि, तेन मार्गेण यदि त्वया गम्यते चेत् कृतकृत्यो भविष्यसि। भगवत्पादाः कथयन्ति कृतकृत्यः अर्थात् आत्मानं धन्यं मन्यमानः इति कृत्यकृत्यः। अहं सौभाग्यशाली अस्मि एतादृशः भावः चिरं तिष्ठति चेत् कृतकृत्यता भवति। कृतकृत्यतायाः इदमेव एकं लक्षणम् अस्ति। अहं धन्यः अस्मि यद् मम जन्म भारतदेशे अस्ति। अहं धन्यः अस्मि यद् मम सम्पर्कः सम्बन्धः शास्त्रैः सह वर्तते। अहं धन्यः अस्मि यत्र गुरुशिष्यपरम्परायाः एकं महत्त्वं वर्तते, तस्यां परम्परायाम् अहम् अस्मि। अहं धन्यः अस्मि यत् प्रातःकाले भगवत्पादानां व्याख्यानं श्रोतुम् अवसरः अस्ति। अहं धन्यः अस्मि यद् विवेकचूडामणिसदृशस्य ग्रन्थस्य उपासनां कर्तुं परमात्मना अवसरः प्रदत्तः वर्तते। अहं धन्यः अस्मि यद् अनेन ग्रन्थेन अहं ज्ञातुं शक्नोमि स्थूलशरीरं किं, सूक्ष्मशरीरं किं, कारणशरीरं किम्। अहं धन्यः अस्मि मम आत्मकल्याणं कुत्र अस्ति तद् ज्ञातुं परमात्मना अवसरः प्रदत्तः वर्तते। अहं धन्यः अस्मि यद् अनया उपासनया जन्म मृत्योः चक्रात् मुक्त्यै अवसरः अस्ति। एतादृशः भावः कैः कारणैः वयं धन्याः तस्यानुभवः अस्माभिः कर्तव्यः, तस्य विचारः प्रतिदिनम् अस्माभिः कर्तव्यः। तेन कृतकृत्यता आगमिष्यति। अतः अहं सौभाग्यसम्पन्नः, अहं धन्यः, अहं कृतकृत्यः, अहं भाग्यशाली, अहं सौभाग्यवान्, एवं प्रकारेण केन केन कारणेन तेषां कारणानाम् एव चर्चा, अन्यत् किमपि न। तादृशः भावः यदि चिरं तिष्ठति चेत् मनुष्यः कृतकृत्यः भवति। भगवत्पादाः अपि कथयन्ति त्वं कृतकृत्यो भविष्यसि, अर्थात् आत्मानं धन्यं मन्यमानः, धन्यतया परिपूर्णः त्वं भविष्यसि। कोऽन्योऽस्ति सदृशो मया इदं वाक्यम् अहङ्कारपूर्णमपि भवितुमर्हति, धन्यतापूर्णमपि भवितुमर्हति। अहं तस्मिन् भारतदेशे अस्मि यस्मिन् भारतदेशे गंगा प्रवहति, ज्ञानगंगा प्रवहति, हिमालयसदृश उत्तुङ्गः पर्वतः अस्ति, यत्र विविधानि मन्दिराणि सन्ति, 12 ज्योतिर्लिङ्गानि सन्ति, 4 धामानि सन्ति, सतां सज्जनानां संगमः वर्तते, धन्यं वृन्दावनमस्ति यत्र भक्तिः नृत्यति, यत्र धेनूनां विशेषतः सम्माननं भवति, यत्र भूमि माता अस्ति। एतादृशी संस्कृतिः यत्र वर्तते तस्मिन् देशे अहम् अवतीर्णः अस्मि वा परमात्मना तत्र मह्यं जन्म प्रदत्तमस्ति इति अस्माभिः यदि बहु धन्यतया विचार्यते चेत् ज्ञातुं शक्यते अस्मासु कृतकृत्यता तु वर्तते। नान्यथा अहं भारतदेशं विहाय अन्यत्र यदि अभविष्यं तर्हि मया एतादृशं ज्ञानं प्राप्तं स्याद्वा न। भूम्याः अपि एकः प्रभावः, देशस्यापि एकः प्रभावः, कालस्यापि एकः प्रभावः,
यैः सह अस्माभिः स्थीयते तेषामपि एकः प्रभावः, सद्ग्रन्थानामपि प्रभावः, तीर्थस्थानानां प्रभावः, धर्मस्थानानां प्रभावः। अत्र विविधानि तीर्थानि सन्ति, अत्र भगवद्गीता सदृशः ग्रन्थः वर्तते। अहं तस्यां भूमौ अस्मि यत्र भगवता श्रीकृष्णेन साक्षात् अर्जुनाय गीतोपदेशः दत्तः आसीत्। तर्हि एवं प्रकारेण अत्र भगवत्पादाः समभवन् इदानीमपि चतुर्षु दिक्षु भगवत्पादाः अर्थात् शङ्कराचार्याः सन्ति। अहं शान्त्या धैर्येण प्रसन्नतापूर्वकं साधनाम् आराधनाम् उपासनां कर्तुं शक्नोमि। दर्भासनं किमिति अहं जानामि, ऊर्णासनमिति किम् अहं जानामि। त्रिकालसन्ध्यां करोमि, त्रिकालसन्ध्या न भवति चेत् द्विकालसन्ध्यां करोमि, नान्यथा सत्संगं करोमि, कथाश्रवणं करोमि, महापुरुषाणां सङ्गः प्राप्यते। एतादृशाः विचाराः यदि अस्माभिः क्रियन्ते, श्रावणमासे प्रभासतीर्थे स्थातुं परमात्मना अवसरः प्रदत्तः अस्ति, एतादृशाः विचाराः क्रियन्ते चेत् वयं कृतकृत्याः इति वयं निश्चयेन ज्ञातुं प्रभवामः। सौभाग्यसम्पन्नता अस्ति। भगवत्पादाः कथयन्ति कृतकृत्यो भविष्यसि। तर्हि बहूनि कारणानि सन्ति वयं कृतकृत्याः इति ज्ञातुं, बहूनि कारणानि सन्ति। किन्तु अत्र भगवत्पादाः कथयन्ति यत्र एषः जगत् आभासः, इदं जगत् आभासरूपं वर्तते। आभासरूपं नाम तर्हि बिम्बप्रतिबिम्बरूपं वर्तते। जगतः आभासः भवति, जगतः प्रतीतिः भवति। कुत्र? तर्हि दर्पणान्तः दर्पणः अस्ति। एवं च तस्मिन् दर्पणे यदा अस्माभिः मुखावलोकनं क्रियते तदानीं तद् बिम्बप्रतिबिम्बभावः वर्तते वा आभास प्रतीतिः वर्तते। किन्तु एका भ्रान्तिः वर्तते। दर्पणे वयं निजरूपं पश्यामः। दर्पणः रूपं दर्शयति, स्वरूपं न दर्शयति। अतः भ्रान्तिः वर्तते। केवलं स्वरूपस्य प्रतीतिः अस्ति, स्वरूपज्ञानं नास्ति। एवं च दर्पणे अवलोकनेन का भ्रान्तिः, कः भ्रमः, कः अध्यासः, किं मिथ्याज्ञानं। बहु उत्तमः अत्र एकः उपायः दर्शितः वर्तते। अस्माभिः विचार्यते अहं दर्पणे पश्यामि तर्हि इदं तु मम वास्तविकं स्वरूपम् अस्ति। स्वरूपं नास्ति, रूपम् अस्ति। रूपमपि वास्तविकं नास्ति, यथार्थदशायां नास्ति। कया रीत्या? तर्हि यदा वयं दर्पणं पश्यामः तस्मिन् समये दर्पणः यस्यां दिशि वर्तते तत्र अस्माभिः मुखावलोकनं क्रियते चेत् अस्माकं मुखं पूर्वाभिमुखं कदाचित् भवति। किन्तु दर्पणे अस्माकं प्रतिबिम्बं यदस्ति तत् प्रतिबिम्बं पुनः पश्चिमाभिमुखं दर्शयति। तर्हि सा भ्रान्तिः, सः भ्रमः। यथा इदानीम् अहं पश्चिमाभिमुखी उपविष्टः अस्मि, तर्हि अत्र यन्त्रे मम मुखं यद् दृश्यते तस्य मुखस्य दिशा वर्तते पूर्वाभिमुखता। इयं भ्रान्तिः, इयं प्रतीतिः, अयम् आभासः। अतः भगवत्पादाः कथयन्ति यत् दक्षिणान्तः पुरं यथा, अत्र पुरं नाम नगरं। दर्पणस्यापि एका प्रतीतिः भवति, एकं नगरम् अस्ति, एका यात्रा वर्तते, तत्रापि एकं ज्ञानं निगूहितं वर्तते। एवं प्रकारेण भगवत्पादैः प्रोक्तं वर्तते यत् तद् ब्रह्म अहम् इति अस्माभिः ज्ञात्वा कृतकृत्यतायाः अनुभवः कर्तव्यः। भगवत्पादाः कथयन्ति कृतकृत्यतायाः अनुभवं कर्तुं तव पार्श्वे बहवः अवसराः सन्ति। यथा अस्माभिः पूर्वम् उक्तम्, अहं तस्यां भूमौ अस्मि यत्र भगवान् समये समये अवतरति।
यदा यदा हि धर्मस्य इति वाक्यं परमात्मना कुत्र चरितार्थं क्रियते? भारतदेशे। अतः कृतकृत्यतायाः एकः अवसरः अस्ति। किन्तु भगवत्पादाः कथयन्ति अहं ब्रह्मास्मि एतादृशं महावाक्यं यत्र विद्वद्भिः चर्चितं वर्तते, एतस्य महावाक्यस्य अनुभूतिं कर्तुं शक्यते। तादृशस्य महावाक्यस्य यदि त्वया अनुभूतिः क्रियते चेत् कृतकृत्यो भविष्यसि इति भगवत्पादैः प्रोक्तं वर्तते। तद्ब्रह्माहमिति ज्ञात्वा अहं तद्ब्रह्म अस्मि इति ज्ञात्वा कृतकृत्यो भविष्यसि। अहं ब्रह्मास्मि इति वाक्यं त्वया स्मर्तव्यं, किन्तु अहम् अहमिति न कर्तव्यम्। अहम् अहमिति करणेन अहं बुद्धिः आगच्छति, अहङ्कारः आगच्छति। भगवत्पादाः कथयन्ति अहं ब्रह्मास्मि इति वाक्यम् अनुसर्तुं शक्यते, किन्तु अहम् आढ्यः अस्मि, अहं धनवान् अस्मि, अहं प्रबुद्धः अस्मि, अहं ज्ञानी अस्मि, अहं एतादृशः अहं तादृशः, एवं प्रकारेण अहम् क्रियते चेत् सः अहङ्कारः अस्ति। तेन अहङ्कारेण मुक्तिः नास्ति, तेन अहङ्कारेण धन्यता नास्ति, तेन अहङ्कारेण कृतकृत्यता नास्ति। किन्तु यदि कैङ्कर्यं वर्तते, दासानुदासो भवितास्मि भूय इति वृत्रमहाराजस्य यः भावः वर्तते, तादृशः भावः यदि त्वयि विराजते चेत् त्वं धन्यः, चेत् त्वं कृतकृत्यः। किन्तु अत्र भगवत्पादैस्तु तानि सर्वाण्यपि कारणानि, सौभाग्यपूर्णानि कारणानि अत्र न चर्चितानि, किन्तु निगूहितानि सन्ति। क्रमेण कृतकृत्यतायाः अनुभवः भविष्यति। साक्षादेव जन्मना एव अहं ब्रह्मास्मि इत्यस्य वाक्यस्य तु अनुभवः न भविष्यति। तदर्थं काचित् यात्रा कर्तव्या भवति। तर्हि प्रतिदिनम् अस्माभिः विचारः कर्तव्यः, केन कारणेन अहं धन्यः अस्मि, केन कारणेन अहं कृतकृत्यः अस्मि, मम कृतकृत्यतायाः के के अवसराः सन्ति, किं किं विचिन्त्य मया एतादृशः विचारः कर्तव्यः भवति। यद् अनेन विचारेण ज्ञातुं शक्यते, अनया घटनया ज्ञातुं शक्यते, अनेन अवसरेण वक्तुं शक्यते यदहं धन्यः अस्मि, अहं कृतकृत्यः अस्मि। तर्हि अद्य अस्माभिः विचारः कर्तव्यः, केन कारणेन वयं धन्याः। यथा भागवत माहात्म्ये धन्या भागवती वार्ता, यदि भागवत कथायाः श्रवणलाभः अस्माभिः प्राप्तः चेत् वयं धन्याः। पुनः उक्तं धन्यं वृन्दावनं येन भक्तिं नृत्यति यत्र च, तद् वृन्दावनं धन्यमस्ति यत्र भक्तिः नृत्यति। तर्हि तद् वृन्दावनं यस्मिन् देशे वर्तते तस्मिन् देशे वयं भवामः, वा परमात्मा कृपां वर्षति चेत् वृन्दावनमपि गच्छामः। एवं च धन्यतायाः अनुभवः अस्माभिः कर्तव्यः। तर्हि यत्र रामः सञ्जातः विचरणं कर्तुं सः निर्गतः, यस्मिन् यस्मिन् स्थाने परिभ्रमणं तेन कृतं, तेषु स्थानेषु मयापि कदाचित् केनचित् व्याजेन परिभ्रमणं कृतमस्ति इति कृत्वा अहं धन्यः। इयं सतां सज्जनानां ज्ञानिपुरुषाणां सद्गुरूणाम् इयं भूमिः वर्तते, तत्र अहम् अस्मि, तत्र अहं निवसामि इति कृत्वा धन्यः। गुरुभिः अहं स्वीकृतः इति कृत्वा अहं धन्यः अस्मि। तर्हि एवं प्रकारेण कानि कानि कारणानि सन्ति, सौभाग्यचिह्नानि सन्ति, तेषाम् अस्माभिः विचारः क्रियते चेत् कृतकृत्यता आगच्छति। तस्याः कृतकृत्यतायाः अन्तिमं सोपानं वर्तते अहं ब्रह्मास्मि इत्यस्य वाक्यस्य अनुभूतिः। एवं च तत्रापि कृतकृत्यता पुनः आगच्छति। तर्हि एकवारम् अस्माभिः स्थित्वा शान्त्या अस्माभिः चिन्तनं कर्तव्यं, मम कृतकृत्यतायाः कारणानि कानि सन्ति। कारणानि सन्ति, वयं यत्र इदानीं भवामः तत्र सौभाग्यसम्पन्नतायाः विषयः तु वर्तते, किन्तु तेषां विषयाणां ज्ञानं नास्ति। तत्र अस्माकं दृष्टिः नास्ति। यत्र अस्माभिः दृष्टिः कर्तव्या वर्तते तत्र दृष्टिः नास्ति, यत्र दृष्टिः न कर्तव्या अस्ति तत्र अस्माभिः दृष्टिः क्रियते। तर्हि अत्र पुनः उक्तं, किमुक्तम्? अस्माभिः सह विचारः कर्तव्यः। कैः कारणैः अहं दुःखी अस्मि, तेषां कारणानां चर्वणा न कर्तव्या।
कैः कारणैः अहं सुखी अस्मि वा सौभाग्यसम्पन्नः वा सौभाग्यसम्पन्ना अस्मि तेषां कारणानां विचारः कर्तव्यः इति सकारात्मकं चिन्तनं। भगवान् रामः वनं गच्छति, प्रत्यागच्छति, तदानीमपि मात्रे कथयति यदहं धन्यः अस्मि यद् मया भवादृशी माता लब्धा। भवादृशी माता लब्धा, भवता उक्तं यत् 14 वर्षाणि यावत् त्वया वनं गन्तव्यमस्ति चेदहं ज्ञातवान्, एवं च अहं सौभाग्यसम्पन्नः सञ्जातः। तातस्नेहो भरतमहिमा क्वापि सौमित्रिभक्तिः सख्यं चापि प्लवगनृपतेः पौरुषं वायुसूनोः सीता सत्यं मम भुजबलं वैरिणां वैरिभावः ज्ञातं सर्वं तव चरणयोर्मातरेष प्रसादः। स्वात्मानं धन्यं मन्ये यद् मया भवादृशी माता लब्धा। रामस्य स्थाने अन्यः कश्चित् भवति चेत् कैकेयीम् उद्दिश्य सः प्रताडयति, भर्त्सनां करोति, किन्तु रामेण तथा न कृतम्। वनभुवि तनुमात्र त्राणमात्रार्पितं मे सकल भुवन भारः स्थापितो वत्समूर्ध्नि तदीय सुकरतायाम् आवयोस्तर्कितायां मयि पतति गरीया नम्बते पक्षपातः। स रामः कथयति भवतु भरतः तव पुत्रः अस्ति, किन्तु त्वया पक्षपातः कृतः मया सह, वा त्वं पक्षपातं कृतवती मया सह। कारणम् अहम् अधिकः प्रियः अस्मि, भरतः तावान् प्रियः नास्ति। कः एवं प्रकारेण चिन्तयितुं शक्नोति? रामः चिन्तयितुं शक्नोति वा श्रीरामस्य देशे यस्य जन्म जातमस्ति सः एवं प्रकारेण कदाचित् चिन्तयितुं शक्नोति? तर्हि वयं तादृशाः, वयं भारतीयाः सनातनधर्मपरायणाः, तस्मिन् धर्मे अस्माकम् आविर्भावः वर्तते यं धर्मं प्रति समग्रस्य विश्वस्य दृष्टिः अस्ति। सर्वे भवन्तु सुखिनः एतादृशी भावना येषां यत्र यस्मिन् धर्मे वर्तते तस्मिन् धर्मे मम आविर्भावः सञ्जातः इति कृत्वा अहं धन्यः अस्मि, अहं कृतकृत्यः अस्मि। इमानि कारणानि महत्त्वपूर्णानि सन्ति, किन्तु अत्र भगवत्पादे यत् कारणं दत्तं वर्तते तत् कारणं तु कदा वयं पूर्णतया ज्ञातुं प्रभवामः, ज्ञातुं शक्नुमः तत्तु कालः एव प्रमाणं, कालः एव वक्ष्यति, कालान्तरे वक्ष्यति। अहं ब्रह्मास्मि इति वाक्यं वक्तुं बहु सरलमस्ति, किन्तु एतस्य महावाक्यस्य अनुभूतिः यदि कर्तव्या अस्ति चेत् सा क्लिष्टा वर्तते, किन्तु अनुभवः कर्तव्यः। भगवत्पादैः शिखरं दर्शितं, यथा भगवान् शङ्करः कैलासशिखरे निवसति तद्वत् भगवत्पादाः श्रीमच्छङ्कराचार्याः अपि ज्ञानमार्गस्य यानि शिखराणि सन्ति तानि शिखराणि ते दर्शयन्ति। यद् इदं तव शिखरं वर्तते तत्र तत् शिखरं प्राप्य त्वया कृतकृत्यतायाः अनुभवः कर्तव्यः। अस्माभिः लघु लघु सुखेषु तथा विचारः क्रियते यदहं सुखी अस्मि, लघु लघु दुःखेषु वयं दुःखिनः भवामः, किन्तु भगवत्पादाः कथयन्ति अहं ब्रह्मा अस्मि तद् ब्रह्माहमिति ज्ञात्वा, अहं ब्रह्म अस्मि तद् अहं ब्रह्म अस्मि इति ज्ञात्वा कृतकृत्यो भविष्यसि इति भगवत्पादैः प्रोक्तं वर्तते। अत्र एकं वाक्यं यदस्ति एतस्य श्लोकस्य पूर्वपदं यदस्ति यत्रेष जगदाभासो दर्पणान्तः पुरं यथा। तर्हि स्मरणं भवति पुनः भगवत्पादानाम् एव एकं स्तोत्रं वर्तते दक्षिणामूर्तिस्तोत्रं। तस्मिन् स्तोत्रे प्रथमे श्लोके एव उक्तं वर्तते यदि परमात्मा कृपां वर्षति चेदद्य एकवारं दक्षिणामूर्तिस्तोत्रम् अस्माभिः पठनीयं। विश्वं दर्पण दृश्यमान नगरी तुल्यं निजान्तर्गतं तत्र भगवत्पादैः प्रोक्तं वर्तते। तर्हि अत्रापि दर्पणान्तः पुरं यथा। तर्हि अत्र भगवत्पादाः कथयन्ति, किं कथयन्ति? यत् दर्पणे त्वया यदवलोक्यते तत्र यद् दृश्यते तदपि पूर्णं सत्यं नास्ति। यथा अस्माभिः पूर्वमुक्तं तद्वत् वयं दर्पणं पश्यामः, दर्पणे अस्माकं प्रतिबिम्बं पश्यामः, अस्माभिः विचार्यते इदं मम स्वरूपं वर्तते, अयम् अहम् अस्मि, किन्तु तत् स्वरूपं नास्ति, रूपम् अस्ति।
स्थूललोचनाभ्यां यद् द्रष्टुं शक्यते तद् रूपम्, ज्ञानलोचनाभ्यां द्रष्टुं शक्यते तत् स्वरूपम्। रूपं दर्पणे द्रष्टुं शक्यते, स्वरूपं सद्गुरुः यदि कृपां वर्षति, कृपां करोति चेत् स्वरूपदर्शनं भवति, स्वस्वरूपानुसन्धानं तदानीं भवति। एवमेव न भवति। कोऽहम् इत्यस्य प्रश्नस्य उत्तरं बहु सरलतया ज्ञातुं न शक्यते। तदर्थं कस्यचित् महापुरुषस्य हस्तः यदि अस्माकं मस्तके भवति चेत् ज्ञातुं शक्यते यद् इदं मम स्वरूपम् अस्ति। तर्हि रूपं तु द्रष्टुं शक्यते। रूपस्य दर्शनाय जागतिकं ज्ञानम् आवश्यकं वर्तते, अर्थात् लौकिकं ज्ञानम् आवश्यकं वर्तते। जगति विद्यमानं ज्ञानं जागतिकं ज्ञानं, जगद्विषयकं ज्ञानं जागतिकं ज्ञानं, तस्य आवश्यकता भवति। कियत् ज्ञानम् आवश्यकम्? अहमस्मि, मम सम्मुखे दर्पणः अस्ति, यदि अहमत्र पश्यामि चेदहं रूपं द्रष्टुं शक्नोमि, तावदेव। वा अहं निर्मलं जलम् अस्ति, एवं च जले यदि अहं स्वात्मानं पश्यामि चेत् तदा तत्रापि मम रूपदर्शनं भवितुमर्हति। किन्तु अस्माभिः कदापि विचारः कृतः यया सरलपद्धत्या अहं दर्पणे रूपं पश्यामि तया एव सरलया पद्धत्या अहं स्वरूपमपि द्रष्टुं शक्नोमि, ज्ञातुं शक्नोमि। तर्हि अस्माभिः अयं विचारः न कृतः, सः विचारः कर्तव्यः वर्तते। इति कृत्वा अत्र पुनः उक्तं तद्ब्रह्माहमिति ज्ञात्वा, ज्ञात्वा कृतकृत्यतायाः अनुभवः कर्तव्यः। आदौ त्वया तद् ज्ञेयं भविष्यति। किं ज्ञेयं भविष्यति? अहं ब्रह्मास्मि इति वाक्यं त्वया ज्ञेयं भविष्यति। इति ज्ञात्वा कृतकृत्यो भविष्यसि इति भगवत्पादैः प्रोक्तं वर्तते। तर्हि अत्र एकं तु स्पष्टं सिद्धं भवति पूर्वपदेन, यावत् कालपर्यन्तं तव दृष्टिः जगत् प्रति अस्ति तावत् कालपर्यन्तम् अहं ब्रह्मास्मि इति महावाक्यस्य अनुभवं कर्तुं न शक्यते। जगद्विमुखा दृष्टिः भवति। यावत् कालपर्यन्तं तव स्थितिः बहिर्मुखा स्थितिः वर्तते वा बहिर्मुखी स्थितिः वर्तते तावत् कालपर्यन्तम् अहं ब्रह्मास्मि इत्यस्य वाक्यस्य अनुभवं कर्तुं न शक्यते। किन्तु यदा त्वया अंतर्मुखित्वेन भाव्यम् अर्थात् आभ्यन्तरजगति त्वया दृष्टिः क्रियते चेत् ज्ञातुं शक्यते यद् अहं ब्रह्मास्मि इत्यस्य महावाक्यस्य तात्पर्यं किम्, अनुभवः कः, अनुभूतिः का, तदत्र प्रोक्तं वर्तते। अस्माभिः विचारः कः कर्तव्यः? यदा वयं दर्पणं पश्यामः विचारः कर्तव्यः वर्तते इदं मम वास्तविकं स्वरूपं नास्ति। वयं तु दर्पणं दृष्ट्वापि तथा विचारयामः, ओहो बहु अभिरामः, अत्र यद् रूपं दृश्यते एतादृशं रूपं तु सम्पूर्णे भूतले कस्यापि नास्ति। अस्माभिः गुरुमुखात् यत् श्रुतमस्ति तत् श्रावयामि। यदा यदा कश्चित् जीवः ऊर्ध्वलोकं त्यक्त्वा अधोलोकं प्रविशति, आगच्छति, तस्मिन् समये ब्रह्मा प्रत्येकं जनस्य कर्णे एकं वाक्यं वदति। सम्पूर्णेऽस्मिन् भूतले यत्र त्वया गमनं क्रियते, यत्र त्वं गच्छसि तत्र भूतले त्वत्सदृशः अन्यः कश्चित् नास्ति इति ब्रह्मा एकं वाक्यम् अस्माकं कर्णे कथयति। पश्चात् अस्माभिः अत्र आगत्य पुनः दर्पणं विलोक्य तस्य वाक्यस्य अनुभवः अस्माभिः कर्तुं शक्यते। अस्माकं सर्वेषाम् अनुभवः, यदा दर्पणं पश्यामः तदानीम् अयमेव भावः आगच्छति, मादृशः अन्यः कश्चित् अभिरामः एतस्मिन् भूतले नास्ति। भगवत्पादाः कथयन्ति सः भ्रमः वर्तते। रूपविषये त्वया चिन्ता कर्तव्या नास्ति, स्वरूपविषये चिन्ता कर्तव्या वर्तते। रूपे जराया भयम् इति तत्र उक्तमस्ति वैराग्यशतके। राजर्षि भर्तृहरिः कथयति, भोगे रोगभयं, कुले च्युतिभयं, वित्ते नृपालाद्भयं, शास्त्रे वादभयं, गुणे खलभयं, काये कृतान्ताद्भयं। अत्र भगवत्पादैः तथैव उक्तं वर्तते। रूपे जराया भयं, मौने दैन्यभयं, बले रिपुभयं, काये कृतान्ताद्भयं, सर्वं वस्तुभयान्वितं भुवि नृणां वैराग्यमेवा भयम्
इति अत्र भयस्थानानि तत्र दर्शितानि सन्ति। तर्हि तेषु स्थानेषु एकं रूपमप्यस्ति। यद् रूपं दृष्ट्वा अस्माभिः आनन्दस्य अनुभवः क्रियते, वस्तुतः सः आनन्दः नास्ति। एकः शब्दः अस्ति सुखम्, एकः शब्दः अस्ति आनन्दः। एतयोर्द्वयोर्मध्ये कः भेदः? तर्हि सुखम् अस्माकं तु नाम केषाञ्चित् जनानां तु तादृशी एव स्थितिः वर्तते यत् सुखम् अस्ति, शास्त्रदृष्ट्या सुखस्य या व्याख्या वर्तते तामेव व्याख्यां सः विचारयति, अयम् आनन्दः अस्ति। सुखं कदाचित् न्यूनं भवति, कदाचित् वृद्धिं गच्छति, तस्य अभिवृद्धिरपि भवति, न्यूनता अपि भवति। आनन्दविषये तथा न भवति। अद्य वयं सुखिनः भवामः, पुनः श्वः कदाचित् अस्माकं स्थितिः तादृशी वर्तते यद् वयम् उदासीनाः, औदासीन्यम् आगच्छति, मुखं म्लानं दृश्यते। कश्चित् पृच्छति, गतदिने तु तव मुखे बहु प्रसन्नता आसीत्, अद्य किमर्थं नास्ति? यदा अस्माकं मुखे प्रसन्नता भवति तदानीं वयं वदामः अहम् आनन्दे अस्मि। आनन्दे अस्मि चेत् आनन्दस्तु अखण्डः भवति, अखण्डानन्दः। अखण्डानन्दस्वामिनः स्वामिनां स्मरणम् अस्माभिः क्रियते, अखण्डानन्दस्वामिनः। तर्हि यस्य आनन्दः अखण्डः अस्ति, अखण्डितः अस्ति, सः आनन्दः अस्ति। अद्य प्रसन्नचित्ते अस्ति, श्वः पुनः मुखं म्लानं वर्तते, तर्हि गतदिने सः आनन्दे न आसीत्, सुखे आसीत्। यथा समुद्रे शुक्लपक्षे जलवृद्धिः दृश्यते, कृष्णपक्षे जलन्यूनता दृश्यते, तद्वत् अस्माकं सुखदुःखविषयेपि तथैव अस्ति। किन्तु आनन्दस्तु अखण्डधारया प्रवहति। बहु क्लिष्टः शब्दः वर्तते, वक्तुं सरलः अस्ति आनन्दशब्दः। यथा अहं ब्रह्मास्मि इति महावाक्यं वक्तुं सरलमस्ति, किन्तु अनुभवं कर्तुं बहु क्लिष्टं जटिलम् अस्ति। तद्वत् आनन्दशब्दः अपि तादृशः वर्तते। परमात्मा सर्वासु अवस्थासु आनन्दे एव भवति। अस्माभिस्तु कदाचित् आनन्दावस्थायां स्थीयते, कदाचित् गतदिवसे वा परयः शब्दः आगतः आसीत्, सदानन्दः, सदाभासः, सदानन्दः। तर्हि परमात्मा सदानन्दः अस्ति, सदा सर्वदा आनन्दावस्थायां भवति। वयं सदानन्दाः न स्मः, वयं गुप्तानन्दाः। अस्माकम् आनन्दः गुप्तः अस्ति, कदाचित् व्यक्तः भवति, पुनः सुसुप्तावस्थायां गच्छति, विलीनः भवति। तर्हि अत्र भगवत्पादैः किं प्रोक्तं? यत् त्वया विचारः करणीयः अस्ति, तव सुखस्य यद् कारणमस्ति तद् कारणं जगदस्ति इति त्वं विचारयसि इति कृत्वा आनन्दस्य विषयः नास्ति, धन्यताया विषयः नास्ति, कृतकृत्यताया विषयः नास्ति। कारणं जगति सुखमस्ति, आनन्दः नास्ति। इदं जगत् सुखं दातुं शक्नोति, किन्तु सुखादपि अधिकं दुःखं दातुम् उद्युक्तं वर्तते जगत्। देवर्षि नारदभक्तिसूत्रे कथयति यत् तत्सुखे सुखित्वम्। अन्यस्य सुखं दृष्ट्वा सुखस्यानुभवः भवति चेत् तव उत्तमा दशा वर्तते। दुःखं दृष्ट्वा, कस्यचित् दुःखं दृष्ट्वा वयं दुःखिनः भवामः, तत्तु बहु सरलं वर्तते। कदाचित् अभिनयं कर्तुमपि शक्यते, यत् तव दुःखं मया विलोकितम्, एतत् श्रुत्वा एतत् ज्ञात्वा अहमपि दुःखी समभवम्। किन्तु अन्यस्य सुखं दृष्ट्वा यदि अस्माभिः सुखस्य अनुभवः क्रियते चेत् देवर्षि नारदः कथयति सा उत्तमा अवस्था वर्तते। एतादृशं न भवति। नान्यथा इदमपि वाक्यं तैः लिखितं स्यात् चेत् चलेत्, तद् दुःखे दुःखित्वम् इति वाक्यम् इति सूत्रं किमर्थं नारदेन न लिखितं, तत् सुखे सुखित्वं लिखितं? स एव भक्तः वर्तते, स एव प्रेमपरायणः अस्ति यद् अन्यस्य सुखं दृष्ट्वा सः स्वयमपि सुखी अस्ति इति अनुभवं कर्तुं शक्नुयात्। तत् क्लिष्टमस्ति, तत्तु बहु सरलमस्ति। दुःखं दृष्ट्वा दुःखानुभवः, इयं तु सरला स्थितिः। सुखं दृष्ट्वा
यदि अस्माभिः तथा अनुभवः क्रियते चेद् उत्तमा स्थितिः। यथा श्रीमद्भागवत महापुराणे चतुर्थस्कन्धे अहं न विस्मरामि चेत् चतुर्थस्कन्धे 8मे अध्याये देवर्षि नारदः एव ध्रुवम् उद्दिश्य कथयति। गुणाधिकान् मुदं लिप्सेद् अनुक्रोशं गुणाधमात् मैत्रीं समानादन्वित् चेत् न तापैरभिभूयते। इयं स्थितिः कदा आगच्छति? कश्चित् सद्गुरुः कृपां करोति चेत् इयं स्थितिः आगच्छति। नान्यथा गुणाधिकान् मुदं लिप्सेत्, अन्यस्य अधिकान् गुणान् दृष्ट्वा चेतसि प्रसन्नता चिरं तिष्ठेत्। कलिकाले तु एतत् शक्यं नास्ति, किन्तु अशक्यमपि नास्ति। यदि अन्यस्य गुणान् दृष्ट्वा अस्माकं चेतसि प्रसन्नता भवेत्, यत् परमात्मना एतस्मै बहवः गुणाः प्रदत्ताः सन्ति, अयं सौभाग्यसम्पन्नः वर्तते। तान् गुणान् दृष्ट्वा अहम् आनन्दम् अनुभवामि, अहं सुखम् अनुभवामि, अहं प्रसन्नताम् अनुभवामि चेत् उत्तमा अवस्था। देवर्षि नारदः कथयति, भो ध्रुव, इयं स्थितिः त्वया प्राप्तव्या वर्तते। भवतु सुरुच्या यद् अभिहितं यत् कथितं, किन्तु तत्र त्वया दोषदर्शनं न कर्तव्यम्। अनुक्रोशं गुणाधमात्, त्वयि यावन्तः गुणाः सन्ति ततोपि न्यूनाः गुणाः कस्मिंश्चित् वर्तन्ते चेत् त्वया दयाभावः तत्र दर्शनीयः, करुणायाः आविर्भावः तत्र भवतु। यद् एतस्मिन् गुणाः न सन्ति तर्हि मयि वर्तन्ते गुणाः एतस्मिन् न सन्ति इति धिया त्वया उच्छलनं न कर्तव्यम्, उच्छृङ्खलता न दर्शनीया। एवं च मैत्रीं समानादन्वित् चेत् न तापैः अभिभूयते, अर्थात् तत्र तापानां स्थानं नास्ति। आदिदैविकतापः, आदिभौतिकतापः, आध्यात्मिकतापः तत्र न भवति, एकस्याम् अवस्थायां भवति। यथा सूर्यः एकस्याम् अवस्थायाम् अर्थात् पूर्णः एव, चन्द्रवत् कदाचित् क्षीणता कदाचित् पूर्णता आगच्छति, एवं प्रकारेण स्थितिः न भवति। अत्र भगवत्पादैः तत् प्रोक्तं वर्तते। अतः जगत् प्रति तव दृष्टिः अस्ति चेत् सुखम् अस्ति, जगत् सुखं दातुं शक्नोति, किन्तु सुखात् अपि अधिकं जगत् दुःखं ददाति। तर्हि किमर्थं जगत् प्रति दृष्टिः कर्तव्या? आभ्यन्तरितमपि एकं जगत् अस्ति, तत्र दृष्टिं करोतु। यथा एकं बाह्यं जगदस्ति तद्वदेकम् आभ्यन्तरितं जगदस्ति, तर्हि दृष्टिः कुत्र कर्तव्या? यदि त्वया अधिकं दुःखं प्राप्तव्यमस्ति चेत् बाह्यजगति तव दृष्टिः भवतु, किन्तु सुखं प्राप्तव्यमस्ति चेत् आभ्यन्तरजगति तव दृष्टिर्भवतु। कारणं दर्पणः बाह्यजगतः एकः विषयः वर्तते, तत्र तव रूपं द्रष्टुं शक्यते, किन्तु आभ्यन्तरजगति अपि एकः दर्पणः अस्ति, तत्र तव स्वरूपं द्रष्टुं शक्यते। बाह्यजगति यः दर्पणः अस्ति सः दर्पणः रूपं दर्शयिष्यति, आभ्यन्तरजगति अपि एकः दर्पणः अस्ति, आत्मा। तस्मिन् दर्पणे तव स्वरूपं ज्ञातुं शक्यते। अतः स्वरूपं त्वया ज्ञेयमस्ति, रूपं ज्ञेयं नास्ति। कारणं रूपं चिरं न तिष्ठति। रूपे जराया वयं यदा वृद्धावस्था आगमिष्यति तदानीम् एतस्य रूपस्य किमपि मूल्यं न भविष्यति। अस्माभिरेव विचार्यते, ओ अहं कीदृशः पुराकाले मम रूपं कीदृशम् आसीत्, सर्वेपि मां दृष्ट्वा चकिताः भवन्ति स्म, किन्तु इदानीम् इदं रूपं तु मह्यमपि न रोचते, तर्हि अन्येभ्यः तु कथं? तर्हि रूपे परिवर्तनं भवितुमर्हति, किन्तु स्वरूपे नास्ति। तर्हि एवं प्रकारेण अद्यापि अस्माभिः अयमेव भावः दृष्टः, अनेन भावेन अस्माभिः स्थातव्यम् इति अत्र कथनस्य तात्पर्यम्। अस्तु, कालः सञ्जातः इति कृत्वा अयं जनः अत्रैव विरमति। धर्मस्य विजयो भूयाद् अधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। ओम।